ईश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशैलयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् बाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तसुप्रजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। यक्षराजसुकम्भगाक्षहरं भुजङ्गभूषणम् शैलराजसुता परिष्कृतचारुवामकळेबरम् श्वेडनीलगलं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारिधभूहुताशन सोमपानिकिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। विश्वसृष्टिविधायिनं पुनरेव पालनतत्परम् संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम्
क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। मृत्युपीतमृकण्डुसूनकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत्। पूर्णमायुरारोग्यतामुखिलार्थसम्पदमादरात् चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्ततः। रत्नस्थाणुशरासनं रजताद्रिशृङ्गनिकेतनम् सिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशैलयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् बाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तसुप्रजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। यक्षराजसुकम्भगाक्षहरं भुजङ्गभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् श्वेडनीलगलं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम्
फलप्रदं सकलाघसङ्घनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारिधभूहुताशन सोमपानिखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। विश्वसृष्टिविधायिनं पुनरेव पालनतत्परम् संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। मृत्युपीतमृकण्डुसूनकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत्। पूर्णमायुरारोग्यतामुखिलार्थसम्पदमादरात् चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्मतः। रत्नस्थाणुशरासनं रजताद्रिशृङ्गनिकेतनम् सिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशैलयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् बाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेभरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तसुप्रजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। यक्षराजसुखं भगाक्षहरं भुजङ्गभूषणम् शैलराजसुता परिष्कृतचारुवामकळेबरम्
त्रिदलं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। कुण्डलीकृतकुण्डलेश्वर कुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारिधभूहुताशन सोमपानिकिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। विश्वसृष्टिविधायिनं पुनरेव पालनतत्परम् संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मृत्युभीतमृकण्डुसूनकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत्। पूर्णमायुरारोग्यतामुखिलार्थसम्पदमादरात् चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्मतः। रत्नस्थाणुशरासनं रजताद्रिशृङ्गनिकेतनम् सिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशैलयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् बाललोचनजातपावकदग्धमन्मथविग्रहम्
भस्मदिग्धकळेभरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः यक्षराजसुखं भगाक्षहरं भुजङ्गभूषणम् शैलराजसुता परिष्कृतचारुवामकळेबरम् श्वेडनीलगलं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारिधभूहुताशन सोमपानिकिलाकृतिम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायिनं पुनरेव पालनतत्परम् संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनादयूधसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मृत्युपीतमृकण्डुसूनकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत् पूर्ण
गुणमायुरारोग्यतामुखिलार्थसम्पदमादरात् चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्मतः। रत्नस्थाणुशरासनं रजताद्रिशृङ्गनिकेतनम् सिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशैलयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् बाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गश्रीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। यक्षराजसुकम्पगाक्षहरं भुजङ्गभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् श्वेडनीलगलं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम्
प्रकाशन सोमपानिखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। विश्वसृष्टिविधायिनं पुनरेव पालन तत्परम् संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। मृत्युपीतमृकण्डुसूनकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत्। पूर्णमायुरारोग्यतामुखिलार्थसम्पदमादरात् चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्मतः। रत्नस्थाणुशरासनं रजताद्रिशृङ्गनिकेतनम् सिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशैलयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् बाललोचनजातपावकदग्धमन्मथविग्रहम् भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गशेखरसिक्तसुप्रजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। यक्षराजसुखं भगाक्षहरं भुजङ्गभूषणम् शैलराजसुता परिष्कृतचारुवामकळेबरम् श्वेडनीलगलं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः। कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम्
मन्दकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारिधभूहुताशन सोमपानिखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः विश्वसृष्टिविधायिनं पुनरेव पालनतत्परम् संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः मृत्युपीतमृकण्डुसूनकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुरारोग्यतामुखिलार्थसम्पदमादरात् चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्मतः रत्नस्थाणुशरासनं रजताद्रिशृङ्गनिकेतनम् सिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशैलयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् बाललोचनजातपावकदग्धमन्मथविग्रहम्। भस्मदिग्धकळेभरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमाः मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहम्
श्वेतरङ्ग श्रीकर सिक्त सुप्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। यक्षराजसुखं पगाक्षहरं भुजङ्गभूषणम् शैलराजसुता परिष्कृतचारुवामकलेबरम् श्वेडनीलगलं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। कुण्डलीकृतकुण्डलेश्वर कुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारिधभूहुताशन सोमपानिकिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। विश्वसृष्टिविधायिनं पुनरेव पालनतत्परम् संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनादयूधसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मृत्युपीतमृकण्डुसूनकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत्। पूर्णमायुरारोग्यतामुखिलार्थसम्पदमादरात् चन्द्रशेखर एव तस्य ददाति मुक्तिमयात्मतः।